सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः दक्षिणायनः शरदऋतुः भाद्रपदमासस्य शुक्लपक्षचतुर्दशी तिथिः सौरवासरश्च चुकाप्त सप्तविंशत्यधिक-एकपञ्चाशत्शतं विक्रमसंवत् 82-द्विसहस्रं सेप्टेम्बर् मासस्य षष्ठीतारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। गुरुଙ୍କ प्रति अकपट श्रद्धा और विश्वास नथिले आध्यात्मिक जगତରେ उन्नति लाभ कराଯାଇ ପାରେ ନାହିଁ। ତେଣୁ ଗୁରୁବାକ୍ୟରେ ଅବିଶ୍ୱାସ ବା ସଂଶୟ କରିବ ନାହିଁ। ଗୁରୁବାକ୍ୟ ବେଦବାକ୍ୟ ବୋଲି ମନେ କରିବ।